Dari haridahanam dari haridahanam dari haridahanam dari दारिद्र्य दहन गणपति स्तोत्रम सुवर्णवर्ण सुंदरम सितैकदंत बंधुरम गृहीतपाशमंकुशं वरप्रदाय भयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहार कुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं किरीटहार कुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम् सूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणं कवीन्द्रचित्तवञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मणु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमं जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् भक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु कामदम् स्तोत्रं पठिते तदजस्रमादराद्धु पुत्रीकळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदाद्धि इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहन गणपतिस्तोत्रम् सम्पूर्णम्। Dari haridahanam dari haridahanam dari haridahanam dari दारिद्र्यदहन गणपति स्तोत्रम सुवर्णवर्ण सुंदरं सितैकदंत बंधुरं गृहीतपाशमंकुशं वरप्रदाय भयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहार कुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं किरीटहार कुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं
प्रभातसूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणं कवीन्द्रचित्तवञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मनु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमं जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु कामदम् स्तोत्रं पठिते तदजस्रमादराद्धु पुत्री कळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदाब्धी इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहन गणपतिस्तोत्रम् सम्पूर्णम् दारि हरिदाहनं दारि हरिदाहनं दारि हरिदाहनं दारि दारिद्र्यदहन गणपतिस्तोत्रम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाय भयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम् किरीटहारकुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं किरीटहारकुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम् प्रभातसूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणं कवीन्द्रचित्तवञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महा
प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु कामदम् स्तोत्रं पठिते तदजस्रमादराद्धु पुत्रीकळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदाब्धी इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहन गणपतिस्तोत्रम् सम्पूर्णम्। दारि हरिदाहनं दारि हरिदाहनं दारि हरिदाहनं दारि दारिद्र्यदहन गणपतिस्तोत्रम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाय भयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियस्फटिकं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियस्फटिकम् सूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणं कवीन्द्रचित्तवञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाय निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मणु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमं जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् भक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु कामदम् स्तोत्रं पठिते तदजस्रमादराद्धु पुत्रीकळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदाब्धी इति श्रीमच्छङ्कर
दारिद्र्यदहन गणपति स्तोत्रम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाय भयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम् सूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणं कवीन्द्रचित्तवञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाय निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मणु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमं जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् भक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु कामदम् स्तोत्रं पठिते तदजस्रमादराद्धु पुत्रीकळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदाब्धी इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहन गणपतिस्तोत्रम् सम्पूर्णम्। दारि हरिदाहनं दारि हरिदाहनं दारि हरिदाहनं दारि दारिद्र्यदहन गणपति स्तोत्रम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाय भयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम् किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम् सूर्यसुन्दरां
सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरम् गृहप्रतीर्णसुन्दरम् युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकम् महाविपत्तिभञ्जकम् षडक्षरास्वरूपिणम् भजे गजेन्द्ररूपिणम् कवीन्द्रचित्तवञ्जकम् महाविपत्तिभञ्जकम् षडक्षरास्वरूपिणम् भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितम् विरूपलोचनस्तुतिम् गिरीशदर्शनेच्छया समर्पितम् पराशाया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मणु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमम् जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् भक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु कामदम् स्तोत्रं पठिते तदजस्रमादराद्धु पुत्रीकळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदात्ती इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहन गणपतिस्तोत्रम् सम्पूर्णम् दारि हरिदाहनं दारि हरिदाहनं दारि हरिदाहनं दारि दारिद्र्यदहन गणपतिस्तोत्रम् सुवर्णवर्णसुन्दरम् सितैकदन्तबन्धुरम् गृहीतपाशमङ्कुशम् वरप्रदाय भयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम् किरीटहारकुण्डलम् प्रदीप्तबाहुभूषणम् प्रचण्डरत्नकङ्कणम् प्रशोभिताङ्घ्रियष्टिकम् किरीटहारकुण्डलम् प्रदीप्तबाहुभूषणम् प्रचण्डरत्नकङ्कणम् प्रशोभिताङ्घ्रियष्टिकम् सूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरम् गृहप्रतीर्णसुन्दरम् युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकम् महाविपत्तिभञ्जकम् षडक्षरास्वरूपिणम् भजे गजेन्द्ररूपिणम् कवीन्द्रचित्तवञ्जकम् महाविपत्तिभञ्जकम् षडक्षरास्वरूपिणम् भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मणु भजामि तुन्दिलम्
चञ्चलार्कमं जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् भक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु कामदम् स्तोत्रं पठिते तदजस्रमादराद्धु पुत्रीकळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदाब्धी इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहन गणपतिस्तोत्रम् सम्पूर्णम्। दारि हरिदाहनं दारि हरिदाहनं दारि हरिदाहनं दारि दारिद्र्यदहन गणपति स्तोत्रम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाय भयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम् किरीटहारकुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकं किरीटहारकुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकम् सूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणं कवीन्द्रचित्तवञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मणु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमं जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् भक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु कामदम् स्तोत्रं पठिते तदजस्रमादराद्धु पुत्रीकळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदाब्धी इति श्रीमच्छङ्कर
गणपतिस्तोत्रम् सम्पूर्णम्। Dari Haridahanam Dari Haridahanam Dari Haridahanam दारिद्र्य दहन गणपति स्तोत्रम् सुवर्णवर्ण सुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाय भयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम्। किरीटहारकुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं किरीटहारकुण्डलं प्रदीपबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम्। सूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितम्। कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणं। कवीन्द्रचित्तवञ्जकं महाविपत्तिभञ्जकं षडक्षरास्वरूपिणं भजे गजेन्द्ररूपिणम्। विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाय। निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मणु भजामि तुन्दिलम्। मदौघलुब्धचञ्चलार्कमं जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम्। भक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम्। दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठिते तदजस्रमादरात्थु। पुत्री कळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदाब्धी। इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहन गणपतिस्तोत्रम् सम्पूर्णम्। Dari Haridahanam Dari Haridahanam Dari Haridahanam दारिद्र्यदहन गणपति स्तोत्रम् सुवर्णवर्ण सुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाय भयप्रदम्। चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम्। किरीटहारकुण्डलं प्रदीपबाहु
प्रदीप्तबाहुभूषणम् प्रचण्डरत्नकङ्कणम् प्रशोभिताम्रियष्टिकम् सूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकम् महाविपत्तिभञ्जकम् षडक्षरास्वरूपिणम् भजे गजेन्द्ररूपिणम् कवीन्द्रचित्तभञ्जकम् महाविपत्तिभञ्जकम् षडक्षरास्वरूपिणम् भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मणु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमं जुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् भक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु कामदम् स्तोत्रं पठिते तदजस्रमादराद्धु पुत्री कळत्र स्वजनेषु मैत्री पुमान् भवेदेकदन्तवरप्रासदाब्धी इति श्रीमच्छङ्कराचार्यविरचितं दारिद्र्यदहन गणपतिस्तोत्रम् सम्पूर्णम् दारि हरिदाहनं दारि हरिदाहनं दारि हरिदाहनं दारि दारिद्र्यदहन गणपतिस्तोत्रम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाय भयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननम् किरीटहारकुण्डलम् प्रदीप्तबाहुभूषणम् प्रचण्डरत्नकङ्कणम् प्रशोभिताम्रियष्टिकम् किरीटहारकुण्डलम् प्रदीप्तबाहुभूषणम् प्रचण्डरत्नकङ्कणम् प्रशोभिताम्रियष्टिकम् सूर्यसुन्दरां वरद्वया प्रधारिणं सरत्नहेमनूपुरा प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डिता प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितम् कवीन्द्रचित्तरञ्जकम् महाविपत्तिभञ्जकम् षडक्षरास्वरूपिणम् भजे गजेन्द्ररूपिणम् कवीन्द्रचित्तभञ्जकम् महाविपत्तिभञ्जकम् षडक्षरास्वरूपिणम्
विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशाया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेश्चमिष्टकर्मणु भजामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमं जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् भक्तिमाननं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम्